ओम मुनित्रयं नमस्कृत्य द्वक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरुच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्माकं क्रमे तत्र सप्तसप्ततितमः पाठः गतपाठः प्रवृत्तः। सप्तसप्ततितमे पाठे अस्माभिः सेदिवस् इति शब्दस्य केचन विशेषाः दृष्टाः। नाम एतत् शब्दसम्बद्धाः सैद्धान्तिकाः केचन विशेषाः तत्र अस्माभिः दृष्टाः। तत्र विगतपाठे सेदिवस् शब्दस्य सेदिवस् इति शब्दात् द्वितीयाविभक्तेः बहुवचने शस् इति प्रत्यये परतः अन्तरङ्गोऽपि इडागमः सम्प्रसारणविषये न प्रवर्तते इत्युक्तं। तत्र कारणम् अकृतव्यूहाः इति परिभाषया, नाम अकृतव्यूहाः पाणिनीयाः इति परिभाषायाः कारणात् अन्तरङ्गः अपि इडागमः प्रकृते न प्रवर्तते इत्युक्तम्। तत्र सेदुषः इति रूपं साधितं। यदि इडागमः अत्र प्रवृत्तः स्यात् तर्हि तु सेद्युषः इति अनिष्टं रूपं भवति स्म। तदिदम् अनिष्टं रूपं न लभ्येत, अतः अकृतव्यूहाः पाणिनीयाः इत्यनेन तत्र इडागमः अन्तरङ्गत्वादपि अत्र न प्रवर्तते इत्युच्यते। परन्तु अस्य विचारस्य खण्डनं तत्र उद्ग्रन्थेषु यद्विहितं, नाम अकृतव्यूहाः पाणिनीयाः इत्यस्य तु अपेक्षा एव नास्ति अत्र। तत्र वकारस्य सम्प्रसारणे उत्वे कृते ततः यणि न यण् कुर्मः चेदपि सम्प्रसारणस्य बहिरङ्गत्वेन असिद्धत्वात् लोपोव्योर्वलि इति लोपे सेदुषः इति रूपं सिद्धं भवत्येव इति युक्तिः तत्र प्रदर्शिता। ततः नाजानन्तर्ये बहिष्टो प्रक्लुप्तिः इति निषेधः तत्र भवति इति न शङ्कनीयम् इति अपि तत्र उक्तम्। तत्र उत्तरकालप्रवृत्तिके अजानन्तर्ये एव तत्प्रवृत्तेः तस्य प्रवृत्तिः भवति इति सिद्धान्त्यते। अतः उत्तरकालप्रवृत्तिके वलिलोपे तस्य अभावः भवति, नाम अजानन्तर्यस्य अभावः भवति। अतः नाजानन्तर्यबहिष्टो प्रक्लुप्तिः इति परिभाषा तत्र न प्रवर्तते, येन ऊढ तत्र सिद्धः एव भवेत्, यस्माच्च वलप्रकत्वं न लभ्येत, यस्माच्च लोपो व्योर्वति इत्यस्य लोपः न भवेत् इति भवता वक्तुं न शक्यते इति तत्र नाजानन्तर्ये बहिष्टो प्रक्लुप्तिः इत्यस्याः परिभाषायाः अपि अत्र प्रवृत्तिः न भवति इति यथामति यथा सामर्थ्यम् अस्माभिः तत्र अवगन्तुं यत्नः कृतः। विस्तरस्तु उद्ग्रन्थे एव द्रष्टव्यः इत्यपि उक्तम्। तदनन्तरं द्वित्राः पूर्वपक्षाः तेषाञ्च निवृत्तयः अथवा युक्तयः, नाम अकृतव्यूहाः पाणिनीयाः इति भाष्ये अनुक्तायाः परिभाषायाः आलम्बनं कुतः स्वीकर्तव्यम् इति इदं, नाम भाष्यादिषु अनुक्तमपि इदं वचनं नाश्रयणीयं, यतोहि प्रकारान्तरेण एव तत्र कार्यं सिद्ध्यति इति केचन अथवा परे अथवा अन्ये विद्वांसः तथा मन्वते इति नागेशः अपि अस्माभिः संक्षेपतया शब्देन्दुशेखरे किञ्चित् दृष्टः। तस्य विचारः अपि अत्र श्रुताः। यद्यपि व्याख्यात्र प्रकृते अकृतव्यूहाः पाणिनीयाः इति परिभाषायाः अनपेक्षा या उक्ता वर्तते, सा अनपेक्षा तदेव उद्ग्रन्थेभ्यः एव तेन स्वीकृता वर्तते इति। प्रकारान्तरेणापि सेदुषः इत्यादीनां रूपाणां सिद्धेः उपायः उद्ग्रन्थेभ्यः व्याख्यात्रा गृहीतः वर्तते इति वः।
एते सर्वेपि अतिरिक्ताः व्याख्यागताः विचाराः अस्माभिः श्रुताः, यद्यपि मूले तु विचारः तथा क्लिष्टः अथवा सुदीर्घः नास्ति। तत्र तु अकृतव्यूहाः पाणिनीयाः इति परिभाषामाश्रित्य प्रकृते अन्तरङ्गः अपि इडागमः निवारितः वर्तते इति एतावानेव तत्र विशेषः दृष्टः। ततः गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः याः आसन् ताः इत्थमासन् अस्माभिः याः पठिताः। किञ्च कृते इति सम्प्रसारणप्रवृत्तावपि वलादित्वरूपनिमित्तनिवृत्त्या इटो निवृत्तौ सेदुष इति निर्वाधम्। निमित्तापाये नैमित्तिकस्याप्यपायः इति न्यायात्। किञ्च पदावधिकान्वाख्याने अपि सेद्वस अस् इति स्थिते इट्सम्प्रसारणयोः प्राप्तौ प्रतिपदविधित्वेन शीघ्रोपस्थितिकत्वात् प्रथमं सम्प्रसारणे वलादित्वाभावादिटः प्राप्तिरेव नास्ति इति सेदुषिति निर्बाधमित्याहुः इति इमाः तत्र उद्ग्रन्थे उक्ताः सिद्धान्तपरतया याः पङ्क्तयः ताः अपि अस्माभिः अत्र श्रुताः पठिताश्च। ततः तत्र एतावान् विषयः अस्माकं गते पाठे प्रवृत्तः। अयं च हलन्तपुल्लिङ्गप्रकरणस्यास्य सप्तसप्ततितमः पाठः सम्पन्नः। अधुना तावत् हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे तत्र अष्टसप्ततितमः पाठः अग्रे आरब्धो भवति। इदानीं किम् अग्रे उच्यमानं वर्तते? ग्रन्थकारेण व्याख्यात्रा च इति अस्ति पठनीयम्। वयं जानीमः एतावता अस्माभिः सेदिवस् इति शब्दस्य विभक्तिद्वयस्य रूपाणि साधितानि वर्तन्ते। प्रथमा, सम्बोधनप्रथमा, द्वितीया च। अन्यानि अपि रूपाणि यानि वर्तन्ते तेषामपि सिद्धिः अत्र अस्माभिः कर्तव्या। तत्र व्याख्याता कथयति सेदुषा सेदिवद्भ्याम् इत्यादि इति कथयति। मूले तत्र सेदुषा तृतीया विभक्तेः एकवचनस्य रूपं प्रदत्तं वर्तते। तत्र तदेव सेदुष् अथवा सेदुस् एतावद् आयाति। नाम इडागमः न भवति, सम्प्रसारणमेव भवति। इडागमः भवति चेदपि तस्य यणि कृते निवारणं भवति। लोपोविरोलित्यनेन यकारस्य लोपः भवति। सेदुस् इत्येव अवशिष्यते। न अकृतव्यूहाः पाणिनीयाः इति परिभाषापक्षे वा अथवा प्रकारान्तरेण याः युक्तयः अस्माभिः साधिताः अथवा दृष्टाः तासां मते वा, नाम अकृतव्यूहाः पाणिनीयाः इति परिभाषा येषां मते नास्ति अथवा यैः नाङ्गीक्रियते तेषां मते वा सेदुस् इति सर्वत्रापि अजादौ विभक्तौ परतः लभ्यते एव। सम्यक्। अतः तत्र टा प्रत्ययः तस्य आ इति अवशिष्यते, षत्वं भवति, सेदुषा इति रूपं सिद्धं भवति। द्विवचने तु सेदिवद्भ्याम् इति उच्यते। कुतः? वसुस्रंसु ध्वंस्वनुडुहान्तः इत्यनेन सकारस्य दत्वं भवति, नाम दकारादेशः भवति। अतः सेदिवद्भ्याम् इति तत्र रूपं सिद्धं भवति। ततः बहुवचने सेदिवद्भिः इति भ्यामादौ सर्वत्रापि दत्वम् अवगन्तव्यम्। चतुर्थी विभक्तेः एकवचने सेदुषे इति। मूले तु सेदुषा सेदिवद्भ्याम् इत्यादि इत्युक्त्वा विषयः उपसंहृतः वर्तते। सेदिवस् इति शब्दसम्बद्धः विषयः। अन्यानि रूपाणि तु अस्माभिः स्वयं साधनीयानि। सम्यक्। तर्हि चतुर्थी एकवचने सेदुषे, द्विवचने सेदिवद्भ्यां, बहुवचने सेदिवद्भ्यः, पञ्चमी एकवचने सेदुषः, ततः सेदिवद्भ्यां, सेदिवद्भ्यः,
षष्ठी सेदुषः सेदुषोः सेदुषां, सप्तमी सेदुषि सेदुषोः सेदिवत्सु, व्याख्याता कथयति सेदिवत्सु, एवं किल। तत्र सकारस्य दकारः भवति, दकारस्य खरिच इत्यनेन चर्त्वं भवति। सकारस्य दकारः केन? तदेव वसुसुरंसु ध्वंसुनुडुहान्दः इत्यनेन सूत्रेण, एवं किल। अतः सेदिवत्सु इति रूपं तत्र सिद्धं भवति। इति सेदिवस् शब्दसन्दर्भे अयं कश्चन विशेषः अत्र सम्पन्नो भवति। एवञ्च प्राक्तनप्रकरणेषु पुनः पुनः अस्माभिः यत् श्रुतं किम्, अकृतव्यूहाः पाणिनीयाः इति परिभाषा निष्फला, निर्मूला, तस्याः प्रयोजनं नास्ति, प्रकारान्तरेणापि कार्याणि सिद्ध्यन्ति इति तस्य विषयस्य पठनं श्रवणं प्रयोजनं वा अस्माभिः विस्तरेण प्रकृतस्थले ज्ञातम्। इतोपि क्वाचित् केषु स्थलेषु अधिकस्पष्टतायै तत्र उद्ग्रन्थः एव अस्माभिः भवति द्रष्टव्यः इत्यपि अस्ति। अग्रे उच्यते हिसि हिंसायाम् इदित्वान्नुम् इति। नाम धातुः वर्तते हिसि इति। अयं हिंसार्थकः धातुः। इदित् धातुः वर्तते, नाम अग्रिमः शब्दः इदानीम् आरब्धः वर्तते, तस्य शब्दस्य विषये उच्यमानं वर्तते। इदित्वान्नुं नाम नुम् आगमः भवति, इदितो नुम् धातोः इत्यनेन। हिसि इत्यत्र यः इकारः तस्य तु लोपः भवत्येव। सम्यक् अग्रे कथयति सुपूर्वात् क्विप्, एवं किल। नाम प्रकृते सु उपसर्गः स्वीक्रियते, तस्मात् हिस धातुः स्वीक्रियते, तस्य नुमागमः भवति हीनस् इति जायते। सुहीनस्, सुहीनस् इत्यस्मात् तदेव क्विप् इति भवति। क्विप् प्रत्ययः कर्त्रादिषु अर्थेषु, कर्तृर्थे सद्यः इत्येव स्थापयामः। ततः इदित्वान्न लोपो न, नाम प्रकृते अनिदितां हलुबधायाः लोपः क्ङिति इत्यनेन तत्र नकारस्य लोपः न भवति। कुतः? यतोहि अनिदितः एव तेन लोपः क्रियते। प्रकृते तु इदित् वर्तते। कः? हिसि इति धातुः, अयं तु इदित् वर्तते, अतः नकारस्य लोपोऽपि अत्र न भवति। अग्रे उच्यते न इत्यनुस्वारः, नश्च इति अनुस्वारः, नाम नश्चापदान्तस्य झलि इत्यनेन अनुस्वारो भवति। यतोहि अपदान्तः अस्ति अयं नकारः, अतः तत्र सुहिंस् इति स्थितिः जायते, एवं किल। ततः कथयति सुहिंस शब्दात् सोर्लोपः, सुहिंस इति शब्दः यः सकारान्तः, यतोहि सकारान्तान् वयं पठन्तः स्मः, तस्मात् सुप्रत्ययः आयाति, तस्य सुप्रत्ययस्य लोपः भवति इति भावः। सम्यक् किमवशिष्यते? सुहिन् स्, एवं खलु। सकारस्य संयोगान्तस्य लोपः, सकारस्य संयोगान्तस्य लोपः इत्यनेन लोपः भवति, एवं खलु। तस्य असिद्धत्वात् न लोपो न, सः संयोगान्तलोपः असिद्धः भवति इति कृत्वा नकारस्य लोपः तत्र न भवति इति भावः। सम्यक् कथयति नापि सर्वनामस्थाने च सम्बुद्धौ इति दीर्घः, तेन न सर्वनामस्थाने च सम्बुद्धौ इत्यनेन दीर्घोऽपि अत्र न भवति। ततः अग्रे उच्यते निमित्तापायत अनुस्वारनिवृत्तिः इति। नाम प्रकृते संयोगान्तलोपः विहितः
तस्य असिद्धत्वात् न लोपो न, नाम संयोगान्तलोपः असिद्धः इति कृत्वा नकारस्य लोपः न भवति, सुहिन् इत्येव अवशिष्यते। नकारस्य लोपः केन न भवति? न लोपः प्रातिपदिकान्तस्य इत्यनेन। अग्रे उक्तं नापि सर्वनामस्थाने इति दीर्घः। सर्वनामस्थाने चासम्बुद्धौ इत्यनेन दीर्घोऽपि न भवति, एवं किल? कुतः? तस्य निमित्तानि कानि? यतोहि सर्वनामस्थाने च असम्बुद्धौ इत्यनेन किमुच्यते? नान्तस्य उबधायाः दीर्घः असम्बुद्धौ सर्वनामस्थाने इत्युच्यते। तर्हि प्रकृते किमवशिष्टं? सु हि न इति, नाम सलोपानन्तरम्, एवं खलु? सु हि न इत्यवस्थायां नाम तत्र पूर्वं तु उक्तं सकारस्य संयोगान्तलोपः तस्य असिद्धत्वात् न लोपो न, नाम संयोगान्तस्य लोपः इत्यस्य असिद्धत्वं वर्तते, अतः नकारस्य लोपः न भवति। आम्, नान्तस्य उपधायाः दीर्घः उच्यते खलु, केन? सुहिन् सौ इत्यनेन, क्षन्तव्यः, सर्वनामस्थाने च असम्बुद्धौ इत्यनेन। तर्हि तद्दृष्टौ अपि प्रकृते संयोगान्तलोपः असिद्धः वर्तते खलु। संयोगान्तलोपः असिद्धः यदि अस्ति तर्हि सकारः तत्रैव तिष्ठति, तर्हि नकारः अन्ते न लभ्यते, नकारः अन्ते नास्ति तर्हि नान्तस्य उपधा अपि तत्र न लभ्यते। कुतः? अलः अन्त्यात् पूर्व उपधा इत्येव उक्तत्वात्। सम्यक्। अग्रे कथयति, निमित्तापायात् अनुस्वारनिवृत्तिः इति। एवं खलु, सकारः एव नास्ति परतः, तर्हि अनुस्वारः कस्य विधेयः? एवं किल? अतः अनुस्वारस्यापि निवृत्तिः भवति। नश्चापदान्तस्य झलि इत्युच्यते खलु, अधुना झल् प्रगत्वं तु नास्ति, अतः अनुस्वारोऽपि कथम्? अतः अनुस्वारोऽपि न तिष्ठति, नकारः इत्येव तिष्ठति। कथयति? सुहिन् इति सौ रूपं वक्ष्यति। सुहिन् इति रूपं सुप्रत्यये परतः अग्रे वक्ष्यति ग्रन्थकारः इति भावः। एवं खलु? तत्र सुहिन्, सुहिंसौ, सुहिंसः इत्येवं रीत्या रूपाणि अपेक्षितानि वर्तन्ते, परन्तु प्रथमाविभक्तेः एकवचने सुहिन् इति नकारान्तमेव रूपं लभ्यते। तच्च कथं लभ्यते इति अस्माकं कृते ग्रन्थकारेण ज्ञापितम्। समीचीनं। ततः अग्रे कथयति, सुहिन् इति सुहिन् इति सौ रूपं वक्ष्यति। ततः अग्रे किं कथयति? तत्र सान्तमहतः इति दीर्घमाशङ्क्य आह। सूत्रं किं? सान्तमहतः संयोगस्य इति दीर्घमाशङ्क्य कथयति। किं? सान्तेति। मूले उक्तं खलु, सान्तमहतः इत्यत्र सान्तसंयोगे अपि प्रातिपदिकस्य एव गृह्यते, न धातोः, महच्छब्दसाहचर्यात् इति। तत्र सूत्रम् अस्माभिः पठितं वर्तते, सान्तमहतः संयोगस्य। अस्य सूत्रस्य सूत्रार्थः अत्र स्मर्तव्यः भवति। किमुच्यते इति चेत्, तत्र सान्तसंयोगस्य महतः यः नकारः तस्य उपधायाः दीर्घः स्यात्, एवं खलु? वा न वा इत्युच्यते। तर्हि तत्र किम् उच्यमानमस्ति पश्यन्तु। मूले सान्तमहतः इति सान्तसंयोगोऽपि प्रातिपदिकस्य एव, नाम सान्तसंयोगः अपि प्रातिपदिकस्य एव अपेक्षितः इति गृह्यते, न तु धातोः। प्रकृते यः सान्तसंयोगः जायते सः धातोः वर्तते, नाम पश्चात् तस्य प्रातिपदिकत्वं सिद्ध्यति, परन्तु ततः पूर्वं मूलावस्थायां तु तस्य धातुत्वम् अस्ति एव खलु। तस्य च धातुत्वस्य बाधो भवितुं नार्हति, एवं खलु? एवं किल? तर्हि तत्र किमुच्यते? प्रातिपदिकस्य एव गृह्यते, न तु धातोः, महच्छब्दसाहचर्यात्। यतोहि तत्र महत् इति शब्दः पठितः वर्तते, अतः महत् इति प्रातिपदिकं वर्तते, अतः तत्र
सहचरित असहचरितयोः सहचरितस्यैव ग्रहणमिति कृत्वा महति इति प्रातिपदिकं वर्तते। अतः प्रातिपदिकत्वं सहचरिते विद्यमाने महत् इति शब्दे वर्तते इति कृत्वा तादृशमिदं प्रातिपदिकत्वम् अस्माभिः तत्र सान्त इत्यस्य सन्दर्भे अपि स्वीकर्तव्यं। क्व सान्तमहतः संयोगस्य इत्यत्र, एवं खलु? तर्हि तेन किं नाम दीर्घो न भवति इति भावः, एवं खलु? अन्यथा सुहिन् इति न स्यात्, सुहीन् इति स्यात् इति भावः। सम्यक् कथयति इति दीर्घमाशङ्क्याः सान्त्यति, नाम सः सिद्धान्तः उक्तः मूले। अग्रे कथयति सुहिन्भ्याम् इति। आं, तर्हि एतावता मूले तावत् सुहिन् इति रूपम् अस्माभिः साधितं वर्तते। द्विवचने औ प्रत्ययः सुहिंसौ इति च रूपं सिद्ध्यति। बहुवचने तावत् सुहिंसः इति च रूपं सिद्ध्यति। सम्यक्। ततः तत्र द्वितीया विभक्तेः अपि रूपाणि द्रष्टव्यानि। यद्यपि सम्बोधनमपि ततः पूर्वं द्रष्टुं शक्यते। प्रकृते सम्बोधने हे सुहिन्, हे सुहिंसौ, हे सुहिंसः इत्येवं रीत्या रूपाणि अवगन्तव्यानि। सम्यक्। ततः द्वितीया तदेव सुहिंसं, सुहिंसौ, सुहिंसः एवं रीत्या द्वितीयाविभक्तेः रूपाणि अपि अत्र ज्ञेयानि। सम्यक्। ततः मूले तु सुहिन्भ्याम् इत्यादि एव उक्त्वा विषयः तत्र समापितः। तृतीयाविभक्तेः एकवचनस्य रूपाणि अत्र द्रष्टव्यानि। कथं? तत्र सुहिंसा इति वक्तव्यं। सुहिंसा द्विवचने सुहिन्भ्याम्, एवं खलु? अत्र तु वसु स्रंसु इत्यादि प्रसङ्गोऽपि नास्ति यत् नकारस्य दकारादेशः स्यात्। द्विवचने सुहिन्भ्यां, बहुवचने तत्र सुहिन्भिः इत्येवं रूपम्। तृतीयाविभक्तेः एकवचने तत्र सुहिने इति किल रूपं स्यात्। सुहिन्भ्याम् एतदनन्तरं व्याख्याता किं कथयन् अस्ति तदपि पश्यामः। कथयति स्वादिषु इति पदान्तत्वात्। स्वादिषु इत्यनेन पदान्तत्वं भवति सुहिन्भ्याम् इत्यवस्थायां। तस्य संयोगान्तलोपे नाम सुहिन्स् इति खलु शब्दः। मूलतः शब्दः सुहिन् इति न, सुहिन्स् इति शब्दः वर्तते। संयोगान्तस्य लोपः इत्यनेन सकारस्य लोपो भवति। संयोगान्तलोपे निमित्तापायात् अनुसारनिवृत्तिरिति भावः। निमित्तः ततः गच्छति, एवं किल? अतः अनुसारप्रवृत्तिरिति भवति, नाम अनुसारस्य तत्र प्रवृत्तिः भवति इति भावः, एवं किल? स्वादिषु इति पदान्तत्वात् तस्य संयोगान्तलोपे, नाम तस्य कस्य क्षन्तव्यः सस्य संयोगान्त, नाम सकारस्य लोपः भवति। परतः किं वर्तते? भ्याम्। ततः अनन्तरम् उक्तमिदं निमित्तापायात् अनुस्वारनिवृत्तिरिति भावः। नाम निमित्तापाये सति अनुस्वारस्यापि निवृत्तिः भवति इत्युच्यते। सम्यक्। तर्हि तत्र तृतीयाविभक्तेः द्विवचने सुहिन्भ्याम् इत्येव रूपं वक्तव्यम् इति भावः, एवं किल? ततः कथयति सुहिन्स्विति इति अग्रिमं रूपम् उच्यमानं वर्तते। अस्माभिः ततः पूर्वं बहुवचनस्यापि अत्र रूपं वक्तव्यं। सुहिन्भिः, एवं खलु? द्विवचने सुहिन्भ्यां, बहुवचने सुहिन्भिः। ततश्च तृतीयाविभक्तेः एकवचने तत्र किं रूपं स्यात्? सुहिसा, एवं खलु? वनवः। सम्यक् उक्तं किल मया? सुहिसा किमर्थं? सुहिंसा इति। वनवः यथा सेदुषा
इत्यत्र वा बहुवचने वा युक्तया प्रयोगः साधितः तद्वत् वा। अतः प्रकृते तृतीयाविभक्तेः एकवचने सुहिंसा इति रूपं साधनीयं स्यात्। द्वितीयाविभक्तेः सर्वाणि रूपाणि उक्तानि वा? आम्, तानि समानानि एव। सम्बोधनस्यापि खलु वक्तव्यानि, हे सुहिन्, हे सुहिंसौ, हे सुहिंसाः। तृतीयाविभक्तेः एकवचने सुहिंसा, सुहिन्भ्यां मूलेव प्रदत्तं, बहुवचने सुहिन्भिः, एवं किल। चतुर्थी विभक्तेः एकवचने सुहिंसे मानवः, ततः सुहिन्भ्यां, सुहिन्भिः इत्येवमेव किल। पंचमी चतुर्थी पंचमी विभक्तेः एकवचने सुहिंसः, सुहिन्भ्यां, सुहिन्भ्यः। षष्ठी सुहिंसः, सुहिंसोः, सुहिंसां। सप्तमी सुहिंसि, सुहिंसोः, सुहिंसु अथवा सुहिंसु इति बहवः। तत्र मूलेपि रूपद्वयं प्रदत्तं वर्तते, सुहिंसु, सुहिंसु इत्येवं रीत्या। सम्यक् इत्यस्ति। नाम नकारस्य तत्र श्रवणं भवत्येव इति भावः, एवं किल। तत्र सप्तमी द्विवचनस्य एव, अधुनैव विवाहः नाम क्षन्तव्यः, सप्तमी विभक्तेः बहुवचनस्य तत्र रूपं प्रदत्तं वर्तते, सुहि नत्स्विति। सुहिनस् मूले प्रदत्तं खलु, सुहिन्नत्सु, सुहिंसु इति रूपद्वयं प्रदत्तं वर्तते खलु। सुहिंसु, सुहिंस्विति इति व्याख्यात्रा उक्तं। तत्र तदेव नाम सुहिनसु इत्यवस्थायां तत्र यः तकारः श्रूयते, एकस्मिन् प्रयोगे तकारः खलु श्रूयमाणः वर्तते, सः कुतः कथं च श्रूयते मानवः। तदेव नश्च इति एकं सूत्रं सन्धिप्रकरणे अस्माभिः पठितं, तेन सूत्रेण तुगागमद्वारा सः तकारः अत्र विकल्पेन श्रूयते इति भावः। सुहिनत्सु, सुहिंसि, सुहिंसोः, सुहिनत्सु, सुहिंसु इति रूपद्वयं। पक्षे अन्यदपि रूपं किल अत्र, सुहिंसु, सुहिंसु, सुहिंसु एवं रीत्या रूपद्वयम् अत्र साधनीयं। सम्यक् किल। तर्हि अयं कश्चन विशेषः अस्य एतत् शब्दविषये भवति। अग्रे इतोपि उच्यमानः वर्तते वा इति भाति। कथयति संयोगान्तलोपे अनुस्वारनिवृत्तिः। सुहिंस् इति सकारस्य संयोगान्तस्य लोपः इत्यनेन निवृत्तिः भवति खलु। सुपः सकारमाश्रित्य पुनः अनुस्वारस्तु न, एवं खलु। सुपः सकारमाश्रित्य पुनः अनुस्वारस्य क्षन्तव्यः, पुनः अनुस्वारः तु न। कुतः? पदान्तत्वात्। सत्यं, पदान्तत्वं लभ्यते खलु। पदान्तत्वं च कथं? पदान्तत्वं तत्र स्वादिषु सर्वनामस्थाने इत्यनेन वर्तते, अतः नश्चापदान्तस्य झलि इत्यनेन तत्र अनुस्वारः कर्तुं न शक्यते। कुतः? यतोहि तत्र नस्य मस्य च अपदान्तस्य इत्युच्यते खलु। प्रकृते स्वादिषु सर्वनामस्थाने इत्यनेन पदत्वं यदि सम्पद्यते तर्हि अपदान्तः अयं नकारः न तिष्ठति, न तिष्ठति इति कृत्वा तत्र अस्य अनुस्वारोऽपि न भवति। अतः सुहिंसु इति, सुहिंसु इति च रूपद्वयम् अत्र अवगन्तुं शक्यम् इति भावः। सम्यक् इति कश्चन विशेषः प्रकृते उक्तः। अन्यत्र च तदेव तृतीया एकवचने सुहिंसे, सुहिंसा, चतुर्थी सुहिंसे, पंचमी सुहिंसः, षष्ठी सुहिंसः, सुहिंसि इत्यादीनि च रूपाणि अस्माभिः उक्तानि एव। तत्रापि स्पष्टता भवतु। सम्यक् इति
अस्मिन् सकारान्ते शब्दे कश्चन विशेषः भवति। अन्येपि केचन सकारान्ताः शब्दाः वर्तन्ते। तेषु कः कः विशेषः इति इदानीम् अग्रे उच्यमानं वर्तते। तत्र अग्रिमः सकारान्तः शब्दः अत्र विमर्शाय स्वीक्रियमाणः वर्तते। सः च वर्तते तत्र इङ्गितं कुर्वन् कथयति व्याख्याता ध्वदिति इति मूले उक्तं खलु। कथयति नाम कथं तस्य सकारान्तत्वं भवति, नाम कथम् अयं शब्दः सकारान्तः वर्तते इति अग्रे कथयन्नस्ति। किं कथयति, ध्वंसु अवस्रंसने, एवं किल। अग्रे कथयति कृतानुस्वारनिर्देशः, नाम वस्तुतः प्रकृते नकारः भवति ध्व न सु इति वस्तुतः स्थितिः भवति, परन्तु तत्र अनुस्वारः नाम नष्टापदान्तस्य झलि इत्यनेन अनुस्वारः कृतः वर्तते। अनुस्वारं कृत्वा अत्र अयं धातुः निर्दिष्टः वर्तते इति भावः। क्व धातुपाठे कथयति क्विप् नाम कर्तरि क्विप् प्रत्ययो भवति। नाम तदेव अवसरंसनं करोति यः सः ध्वद् अथवा ध्वत्। अग्रे उच्यते अनुस्वारस्य असिद्धत्वात् अनिदिताम् इति न लोपः इति। अनुस्वारः यः अत्र विहितः वर्तते सः केन विहितः, नष्टापदान्तस्य झलि इत्यनेन विहितः। तर्हि अनिदितां हर्वधायाः इति इत्यस्य सूत्रस्य दृष्टौ तु तत्र अनुस्वारविधानम् असिद्धं वर्तते। अतः तद्दृष्टौ तु तत्र नकारः एव वर्तते, अतः नकारस्य लोपः भवति। नकारस्य लोपात् परं तत्र तदेव ध्वस् इति स्थितिः लभ्यते, एवं खलु। अग्रे कथयति सोर्लोपः नाम ध्वस् एतस्मात् सुप्रत्ययः विधीयते। कुइबन्तत्वात् प्रातिपदिकसंज्ञा अस्ति एव किल, अतः क्विप् प्रत्ययः क्रियते। क्विपः सर्वलोपः भवति। आम् नाम तदेव ध्वस् इति खलु या स्थितिः लब्धा वर्तते, ततः तदेव कुइबन्तत्वात् प्रातिपदिकसंज्ञा भवति, प्रातिपदिकत्वात् सुप्रत्ययः तत्र भवति। सोर्लोपः इत्युच्यते। तत्र ध्वस् सु इत्यवस्थायां सु इत्यस्य लोपात् परम् अग्रे कथयति वसुस्रंसु इति दत्त्वं। वसुस्रंसु ध्वंस्वनुडहान्तः ध्वंस् इति धातुः पठितः खलु तत्र, तस्य अत्र इदानीं रूपाणि उच्यमानानि वर्तन्ते। तस्य दत्त्वं भवति नाम सकारस्य दकारादेशः भवति। किमायाति ध्वद् इति। अग्रे कथयति वावसाने इति चर्तुविकल्पः इति भावः, नाम ध्वद् इति यदा लभ्यते तदा वावसाने इत्यनेन विकल्पेन चर्तुं भवति। ध्वत् ध्वद् इति रूपद्वयं तत्र अस्माकं सविधे उपलब्धं भवति इति भावः। सम्यक्। अग्रे कथयति अग्रे एवमिति कथयन्नस्ति व्याख्याता, परन्तु ततः पूर्वम् अन्यानि अपि रूपाणि द्रष्टव्यानि कस्य ध्वस् इति शब्दस्य। नाम तत्र नकारस्य लोपः भवति, अतः मूले रूपद्वयम् इतोपि प्रदत्तं वर्तते। किं ध्वसौ ध्वसः इति। तर्हि एकवचने नाम एकवचने तु ध्वत् ध्वद्, ततः ध्वसौ ध्वसः एवं रीत्या रूपद्वयं प्रदत्तं वर्तते प्रथमायाः। सम्बोधने तावत् हे ध्वत् हे ध्वद् हे ध्वसौ हे ध्वसः इत्येवं रीत्या रूपाणि भवन्ति। द्वितीयायां ध्वसं ध्वसौ ध्वसः, तृतीयायां तत्र ध्वसा इति भवति, एवं खलु। भ्यामादौ तु स्वादिषु सर्वनामस्थाने इत्यनेन पदत्वं भवति, अतः वसुस्रंसु ध्वंस्वर्णुहान्तः इत्यनेन सूत्रेण पदान्ते सकारस्य दकारः भवति, अतः ध्वद्भ्याम् इति तृतीयाद्विवचने भवति, बहुवचने ध्वद्भिः इति भवति। चतुर्थी विभक्तेः एकवचने ध्वसे, ध्वद्भ्यां ध्वद्भ्यः, पञ्चम्यां ध्वसः, ध्वद्भ्यां ध्वद्भ्यः, षष्ठ्यां ध्वसः ध्वसोः ध्वसाम् इति, सप्तम्यां ध्वसि ध्वसोः ध्वत्सु इति रूपं भवति। तत्र तदेव
सकारस्य दकारः भवति वसुसृंसु ध्वंसुणुहान्तः इत्यनेन। ततः च तत्र खरिच इत्यनेन दकारस्य स्थाने तकारः भवति, ध्वत्सु इति रूपं तत्र सिद्धं भवति। एवञ्च एवं ध्वत्सु इति रूपं तत्र सिद्धं भवति तावदेव। इति ध्वंस इति शब्दस्य रूपाणि। वस्तुतः ध्वस् इति शब्दः तत्र भवति, न लोपः क्षन्तव्यः। अनिदितां हलोधायाः इत्यनेन तत्र नकारस्य लोपः अस्माभिः दृष्टः एव। इदानीम् अग्रे कथयति, एवमिति व्याख्याता इङ्गितं करोति। मूले द्रष्टव्यं, मूले तदेव ध्वत् ध्वद् ध्वसौ ध्वसः ध्वद्भ्याम् एवं रीत्या उक्त्वा अनन्तरम् एवं स्रत् इत्युक्तं वर्तते। नाम अग्रिमः शब्दः अस्माकं सकारान्तः भवति स्रंस् इति, स्रंस् इति, एवं खलु। तदेव व्याख्याता तस्य सिद्धिविषये कथयन्नेव अस्ति। स्रंसु अवस्रंसने इति, क्विवादिपूर्ववत् इति। स्रंसु अवस्रंसने इति धातोः क्विब् इति भवति। किञ्च तदेव नाम प्रकृते अनिदितां हलोधायाः इति इत्यनेन तत्र नकारस्यापि लोपः भवति। यतोहि उपदेशावस्थायां तु तत्र नकारः एव भवति, तस्य नकारस्य सकारः अत्र क्षन्तव्यः, अनुस्वारः अत्र लब्धो भवति। सम्यक्। ततः कथयति, स्रंसु अवस्रंसने क्विवादिपूर्वदिति भावः। तर्हि सर्वाणि अपि रूपाणि पूर्वदेव। किं स्रत् स्रद् एवं खलु, स्रसौ स्रसः एवं किल, एषा प्रथमा सम्बोधने। हे स्रत् हे स्रद् हे स्रसौ हे स्रसः एवं रीत्या रूपाणि। तृतीयायां तु स्रसा स्रद्भ्यां स्रद्भिः, चतुर्थी स्रसे स्रद्भ्यां स्रद्भ्यः, पंचमी स्रसः स्रसो स्रद्भ्यां स्रद्भ्यः, षष्ठी स्रसः स्रसोः स्रसां, सप्तमी स्रसिः स्रसोः स्रत्सु एवं रीत्या अस्य शब्दस्य च रूपाणि अस्माभिः ज्ञातव्यानि। ततः तत्र अग्रे उच्यते, पूञ्यपवने अस्मात्, नाम अग्रिमः शब्दः अधुना स्वीक्रियमाणः वर्तते। पुंस् इति शब्दः सकारान्तः भवति, पुल्लिङ्गश्च भवति, अतः तस्य रूपाणि अधुना अत्र उच्यमानानि वर्तन्ते। सम्यक्। तत्र कथयति, पूञ्यपवने नाम कथं तस्य मूलतः सिद्धिः भवति इत्येतस्मिन् विषये कथयन् अस्ति। पूञ्यपवने अस्मात् नाम कस्मात्, अस्मात् धातोः इति भावः। पूञ्यपवने अस्मात् कथयति, पुंसो डुंसुन् इति इदं सूत्रम् अस्माभिः पुंसकोकिलः इति शब्दश्रवणसमये इति उदाहरणस्य साधनवेलायां तत्र किं नाम सन्धिप्रकरणे अपि श्रुतम् आसीत् इदं सूत्रम्। एवं खलु। अस्तु, अग्रे पश्यामः। तत्र वा अथवा इदुदुपधस्य चापप्रत्ययस्य इत्यत्र क्वचित् पठितमिति स्मरामि। पुंस्कोकिलः इत्यत्र पठितमिति स्मरामि। अस्तु, व्याख्यायां तत्रापि। अस्तु, तर्हि पूञ्यो डुंसुन् कोऽर्थः नाम पूञ्यपवने इति यः धातुः यस्य पू इति अवशिष्यते, नाम ञकारस्य इतिसंज्ञत्वात् लोपः भवति। सम्यक्। तस्मात् डुंसुन् इति प्रत्ययो भवति। कथयति, इति उणादिसूत्रेण डुंसुन् प्रत्ययः इति। उणादिसूत्रेण डुंसुन् इति प्रत्ययो भवति। तस्य किमवशिष्यते? तस्य उंस् इति अवशिष्यते। एवं खलु। तदेव कथयति, डकारः नकारः उकारश्च इति। डकारस्यापि इतिसंज्ञा भवति, उकारस्यापि इतिसंज्ञा भवति, नकारस्यापि इतिसंज्ञा भवति। किमवशिष्यते? उंस् इति अवशिष्यते। उंस् नाम उ, तदनन्तरम् अनुस्वारः, तदनन्तरं स्, एतद् अवशिष्यते।
एवं खलु। का स्थितिः जायते? पू उंस् तत्र कथयति व्याख्याता डित्तुसामर्थ्यात् अभस्यापि टेर्लोपः। नाम टेः इत्यनेन सूत्रेण प्रकृते पू इत्यत्र यः टी भागः वर्तते, कः टी भागः? तत्र उ इति अस्ति। अचोन्त्यादि टी इत्यनेन तस्य टित्वं भवति व्यपदेशीवद्भावं पुरस्कृत्य। सम्यक्। अतः तत्र टेः लोपः भवति। पु उंस् मेलनेन पुंस् इति सिद्ध्यति। सम्यक्। कथयति पुंसशब्दात् सुत्पत्तिः। नाम पुंस इति सकारान्तः यः शब्दः तस्मात् सुप्रत्ययः उत्पद्यते। नाम तस्य पुंस इति कृदन्तत्वं भवति खलु तस्य। अतः कृत्तद्धितसमासाश्च इत्यनेन प्रातिपदिकत्वं भवति। यतोहि औणादिकः डुम्सुन् प्रत्ययः कृतकोटौ एव अन्तर्भवति। यतोहि कृत्सु एव औणादीनां तत्र परिगणनं सूत्रकारेण कृतं वर्तते। अतः सम्यक्। ततः पुंसशब्दात् सूत्पत्तिः इत्युच्यते। पुंस् सु कथयति तत्र सुटिविशेषमाह इति। नाम सुटि परतः कश्चन विशेषः वर्तते। नाम सु औजस् अम् औट् एतेषु पञ्चसु प्रत्ययेषु परतः कश्चन विशेषः वर्तते। स च विशेषः अग्रे यत् सूत्रं पठ्यमानं वर्तते तेन सूत्रेण उच्यते। सूत्रं वर्तते पुंसोऽसुङ् इति। सूत्रे द्वे पदे स्तः। पुंसः इत्येकम्, असुङ् इति च अपरम्। तत्र पुंसः इति षष्ठीविभक्तेः एकवचनान्तं रूपं भवति। असुङ् इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। आहत्य द्वे पदे अस्मिन् सूत्रे भवतः प्रकृते किं किम् अनुवर्तते इति व्याख्याता कथयन् अस्ति। इतोतु सर्वनामस्थाने इत्यतः सर्वनामस्थाने इति अनुवृत्तिम् अभिप्रेत्य शेषपूरणेन सूत्रार्थं व्याचष्टे। नाम एताम् अनुवृत्तिम् अत्र पुरस्कृत्य शेषपूरणेन सूत्रार्थं कथयति इति भावः। सूत्रार्थः मूले इत्थमुक्तः। व्याख्याता तत्र इङ्गितं करोति। सर्वनामस्थान इति मूले पश्यामः। सर्वनामस्थाने विवक्षिते पुंसः असुङ् स्यात् इति। एवं किल। वस्तुतः शेषपूर्णेन सूत्रार्थकथनं नास्ति। यतोहि पुंसः असुङ् इति उभयमपि सूत्रार्थे दृश्यते। कदाचित् व्याख्यातुः समये तथा अत्र नाम पाठः स्यात् मूले, यत्र सर्वनामस्थाने विवक्षिते इति उक्तं स्यात्। एवं खलु। अस्माकं सविधे तु सूत्रस्थविद्यमानानि पदानि सूत्रार्थे अपि दृश्यमानानि सन्ति। अस्माकं सविधे यः पाठः वर्तते तस्मिन् इति भावः। सर्वनामस्थाने विवक्षिते पुंसः असुङ् स्यात् इति। सम्यक्। तर्हि तत्र अग्रे उच्यते पुंसः असुङ् स्यात् सर्वनामस्थाने इति फलितम्। नाम इति सूत्रार्थः लब्धो भवति। स च मूले अपि उक्तः एव वर्तते। एवं खलु। तर्हि पुंस इत्यस्य स्थाने असुङ् इति भवति। असुङ् च तत्र ङित् वर्तते। एवं खलु। तस्मिंश्च तदेव नाम अस् इत्येव अवशिष्यते। ङकारस्यापि संज्ञा उकारः उच्चारणार्थकः अस्ति मानव इति अग्रे कथयिष्यते। सद्यः व्याख्याता किं कथयति इति पश्यामः।
सूत्रार्थे एव कश्चन विचारः तत्र क्रियमाणः वर्तते। नाम विवक्षिते इति अर्थः कुतः आगतः? सर्वनामस्थाने विवक्षिते इत्येवम् अर्थः कुतः लब्धः इत्यत्र विचारः क्रियमाणः अस्ति। तदेव उच्यते अग्रे। ननु तत्पुरुषात् परमपुंसशब्दात्, एवं खलु सुटि, एवं किल, परमपुंस इति शब्दः वर्तते। परमश्चासौ पुमान् च इत्यस्मिन् इति विवक्षायां मूलशब्दः कः? परमपुंसशब्दः। यद्यपि अस्माभिः तु पुमान्, पुमांसौ, पुमांसः इत्यादीनि रूपाणि साधयिष्यन्ते, तथापि विवक्षिते इति सूत्रार्थे यत् श्रूयते, किं सर्वनामस्थाने विवक्षिते, सः अर्थः कथमायाति अथवा किं तस्य अर्थस्य प्रयोजनम् इति इदानीं चर्चा अत्र क्रियमाणा अस्ति। तदेव कथयति। ननु तत्पुरुषात् परमपुंसशब्दात् सुटि, नाम सुटि परतः, असुङादेशात् प्रागेव, असुङ् इति आदेशः प्रवर्तेत, ततः पूर्वमेव समासस्य इति अन्तोदात्तत्वं पकारात् उकारस्य स्यात्। सूत्रं वर्तते किं? समासस्य, तेन अन्तोदात्तत्वं विधीयते। तर्हि तेन सूत्रेण असुङादेशात् पूर्वमेव अन्तोदात्तत्वं स्यात्। नाम परमपुंस इत्यत्र पकारात् परतः यः उकारः वर्तते, अनुस्वाराच्च पूर्वं पकाराच्च परतः यः उकारः वर्तते, तस्य अनुदात्तत्वं स्यात्। एवं खलु? कथयति सर्वनामस्थानोत्पत्तेः प्रागेव, नाम सर्वनामस्थानसंज्ञकः प्रत्ययः यः वर्तते तस्मात् प्रागेव समासस्वरस्य अन्तरङ्गत्वात् प्राप्तेः, नाम समासस्वरः यः विधीयते केन? समासस्य इत्यनेन, तस्य अन्तरङ्गत्वात् तत्र प्राप्तिः भवति इति कारणात्। सम्यक् कथयति इष्यते तु असुङीकृते परमपुमस् इत्यत्र मकारात् अकारस्य। अवगम्यते? नाम प्रकृते अन्तोदात्तत्वं यद्वर्तते तत् क्व इष्यते? नाम असुङ् भवतु, एवं खलु? तत्र पुंस् इत्यत्र सकारस्य असुङ् अस् इति आदेशः, असुङ् इत्यस्य अस् अवशिष्यते खलु? तर्हि परमपुम् अस् परमपुमस्, एवं किल? परमपुमस् इत्यत्र मकारात् परतः यः अकारः वर्तते तस्य अकारस्य वस्तुतः इष्यते। किम् इष्यते? अन्तोदात्तत्वम्। अतः आह किमाह विवक्षिते इति। विवक्षिते एतदर्थम् उक्तम्। नाम सर्वनामस्थाने विवक्षिते पुंसः असुङ् स्यात् इति। तेन किं? तेन अग्रे उच्यते। कथयति पुंसो सुङ् इत्यत्र सर्वनामस्थाने इति परसप्तमी। नाम पुंसो सुङ् इत्यत्र सर्वनामस्थाने इति या सप्तमी आयाति सा न परसप्तमी, नाम परसप्तमी न इति। इतो सर्वनामस्थाने इत्यतः सर्वनामस्थाने इति अनुवर्तते खलु। अतः सा परसप्तमी नास्ति। कुतः? कथयति नाम तर्हि किं कथयति? किन्तु विवक्षिते इति अध्याहृत्य सर्वनामस्थाने प्रयोक्तुम् इष्टे सति ततः प्रागेव असुङ् इत्यर्थः आश्रीयते इति। नाम सर्वनामस्थाने विवक्षिते, नाम सर्वनामस्थानस्य विधानम् एतावता न कृतं भवति, एवं खलु? सर्वनामस्थाने विवक्षिते, नाम सर्वनामस्थाने प्रत्ययस्य विवक्षायां, नाम करिष्यते, तस्य विधानं करिष्यते, एतावता न कृतं वर्तते, एतावता तस्य विवक्षा मात्रमेव कृतं वर्तते, एवं खलु? कथयति अध्याहृत्य सर्वनामस्थाने प्रयोक्तुम् इष्टे, सर्वनामस्थाने प्रयोक्तुम् इष्टे सति ततः प्रागेव, नाम सर्वनामस्थानसंज्ञकात् पूर्वमेव असुङ् इत्यर्थः, नाम असुङ् भवति इत्यर्थः आश्रीयते। एवं रीत्या तत्र अर्थः आश्रितो भवति इति।
सम्यक् कथयति। एवञ्च सर्वनामस्थानोत्पत्तेः प्रागेव सर्वनामस्थानस्य उत्पत्तेः पूर्वमेव असुङि कृते नाम असुङ् इति भवति। का स्थितिः तर्हि जायते? परमपुमस् तदेव कथयति। समासस्य इति अन्तोदात्तत्वं परमपुमस् इत्यत्र मकारात् अकारस्य भवति इति न दोषः इति भावः। नाम एतादृश अर्थकरणस्य इदं प्रयोजनं भवति। यत् परमपुमस् इत्यत्र मकारात् अकारस्य तत्र अन्तोदात्तत्वं भवेत्, न तु परमपुंस् इत्यत्र पकारात् परतः विद्यमानः यः उकारः तस्य उदात्तत्वं न भवेत्। सम्यक्। अग्रे पुनः अत्र कश्चन विचारः अस्ति उच्यमानः। न च परसप्तमीपक्षे अपि, नाम अत्र विषयसप्तमी नास्ति, परसप्तमी एव अस्ति। परसप्तमी यदि स्वीक्रियते तदापि कथयति सर्वनामस्थानोत्पत्तेः प्राक् अन्तरङ्गोऽपि समासस्वरः पकारात् उकारस्य अकृतव्यूहपरिभाषया न भवति। सम्यक्। अत्र अकृतव्यूहाः पाणिनीयाः इति परिभाषाबलात् अन्तरङ्गोऽपि समासस्वरः पकारात् उकारस्य न भवति। आदौ प्रकृते असुङादेशः एव भवति, तदनन्तरं समासस्वरः भवति। अकृतव्यूहाः पाणिनीयाः इति परिभाषां पुरस्कृत्य कुतः कथयति? असुङीकृते पकारात् उकारस्य समासान्ततायाः प्रणङ्क्षत्वात् इति वाच्यम्। असुङ् यदि क्रियेत तर्हि पकारात् उकारस्य समासान्तता न तिष्ठति। समासान्ततायाः प्रणङ्क्षत्वा नाम तस्याः नाशः भवति। समासान्ततायाः समासान्तत्वं तत्र न भवति इति वाच्यं। नाम इति न वाच्यं, न च वाच्यम् इत्यत्र वर्तते। नाम एवं न वक्तव्यम् इत्यर्थः। एवं खलु? नाम असुङ् यदि कृतः तर्हि पकारात् उकारस्य समासान्तता न भवति खलु? मानव। अतः अकृतव्यूहपरिभाषया प्रकृते असुङ् एव आदौ भवतु। एवं खलु? समासस्वरः अन्तरङ्गोऽपि अत्र आदौ न प्रवर्तते। अकृतव्यूहपरिभाषया आदौ असुङ् एव भवतु। अथ परमपुमस् इत्यत्र अकृतव्यूहपरिभाषया अपेक्षितस्य एव उदात्तत्वं लप्स्यते। एवं खलु कथयति? तथा न वक्तव्यं। नाम पूर्वपक्षिणः कृते उच्यमानं वर्तते, एवं न वक्तव्यं भवता। कुतः कथयति? विवक्षितः इत्यर्थाश्रयणेन एव एतेनैव सिद्धे, नाम एतादृश अर्थाश्रयणेनैव सिद्धे अकृतव्यूहपरिभाषायाः अस्वीकार्यत्वात् इति भावः। अकृतव्यूहपरिभाषा अत्र स्वीकर्तव्या इति नास्ति। नाम लाघवेनैव अपेक्षितसिद्धान्तः अथवा अपेक्षितः यः अर्थः अस्ति तस्य सिद्धिः पुष्टिर्वा जायते किल लाघवेनैव, नाम विवक्षिते इति अर्थलाघवेन एव। अतः एवं रीत्या अर्थस्वीकारेण एव अकृतव्यूहपरिभाषा अत्र न स्वीकर्तव्या, वृथा गौरवं न कर्तव्यम् इति भावः। सम्यक्। इति एतावत् प्रतिपाद्य, नाम विवक्षिते इति अर्थः कुतः कृतः तस्य एतावत् प्रयोजनम् उक्त्वा अग्रे कथयति। अत्र असुङि उकारः इत्। सम्यक्। उकारस्य इति संज्ञा वर्तते। पूर्वं शङ्कितमासीत् खलु अस्माभिः यत् उच्चारणार्थो वा इति संज्ञको वा इति चेत् उच्चारणार्थकः नास्ति, इति संज्ञकः अस्ति इति केषाञ्चन मतम्। अस्तु कथयति? अत्र असुङि उकारः इत् उदितकार्यार्थः, नाम उदितकार्यनिमित्तम् अत्र उकारः इति संज्ञकः स्वीकर्तव्यः। उदितकार्यं किं तदग्रे ज्ञास्यते।
इति प्राचीनमतं दूषयितुमाह। नाम एवं रीत्या प्राचीनाः यद् कथयन्ति, नाम अत्र उकारः इति संज्ञकः वर्तते इति तेषां मतं दूषयितुं, नाम तेषां मतस्य दूषणाय आह कथयति। किम् असुङः उकारः उच्चारणार्थः इति मूले साक्षात् उक्तं खलु स्पष्टतया। असुङ् इत्यत्र यः उकारः वर्तते सः उकारः उच्चारणार्थकः वर्तते इति भावः। एवं खलु व्याख्याता कथयति तत्र नत्वित् संज्ञकः, नाम इति संज्ञकः नास्ति। कुतः? प्रयोजनाभावात् इति। प्रयोजनं नास्ति। तर्हि उदित्कार्यार्थः उकारः इति कर्तव्यः इति प्राचीनैः अत्र यत् प्रयोजनं दर्शितं तस्य का कथा? तदेव अग्रे कथयन् अस्ति। ननु उदित्कार्यम् अस्ति प्रयोजनम् इत्यतः आह। उदित्कार्यं प्रयोजनं भवति, तर्हि कुतः अस्य इत्थं न स्वीक्रियते, कुतः उच्चारणार्थकत्वमेव स्वीक्रियते इति चेत् उदित्कार्यं यत् साध्यते प्राचीनैः प्रकृते तत्तु प्रकारान्तरेणापि सिद्ध्यति। कुतः? तत्र कथयति पुंसोडुन्सुन् इति प्रत्ययस्य उयित्वेन एव नुं सिद्धेरिति मूले पश्यामः। कथयति बहुपुंसी इत्यत्र उयितश्च इति ङीबर्थं कृतेन पुंसो डुंसुन् इति प्रत्ययस्य उगित्वेन एव नुं सिद्धेः इति। एवं खलु प्रयोगः अस्ति बहुपुंसी इति। कथयति अग्रे व्याख्याता ननु विनिगमनाविरहः इत्यतः आह। नाम पुञो डुंसुन् इति प्रत्ययस्य उगित्वेन एव नुं सिद्धिः भवति इत्यत्र किं विनिगमकम् इति चेत् तद् कथयति बहुपुंसी इत्यत्र उगितश्च इति ङीबर्थं कृतेन इति। अत्र मूले पङ्क्तेः यः क्रमः अस्ति खलु तं क्रमम् अग्रे पृष्ठे कृत्वा व्याख्याता अवगमनसौकर्येण उक्तवान् अस्ति। मूले तु बहुपुंसी इत्यत्र उगितश्च इति ङीबर्थं कृतेन इति पङ्क्तिः पूर्वमस्ति। इति पङ्क्तेः अयं भागः पूर्वमस्ति। पुञोडुंसुन् इति प्रत्ययस्य उगित्वेन एव नुं सिद्धेः इति पङ्क्तिः परतः वर्तते। व्याख्याता अहं चिन्तयामि अन्वयसौकर्येण एवं कथयन् अस्ति। तदेव पुनः पश्यन्तु व्याख्यां ननु उदितकार्यम् अस्ति प्रयोजनम् इत्यतः पुंसो डुंसुन् इति प्रत्ययस्य उगित्वेन एव नुं सिद्धेः। नाम उदितकार्यं नुं खलु उगितां सर्वनामस्थाने धातोः। सः नुं तु तत्र पुञो डुंसुन् इति प्रत्ययस्य उगित्वं वर्तते खलु, अतः तस्य उगित्वं पुरस्कृत्य एव सिद्ध्यति। कथयति ननु विनिगमनाविरहः इत्यतः आह। नाम प्रकृते किं विनिगमकम् एवं खलु। अत्र प्रमाणं किं कथयति बहुपुंसी इत्यत्र उगितश्च इति ङीबर्थं कृतेन इति। नाम कश्चन प्रयोगः अस्ति, सः साधनीयः। कः? बहुपुंसी इति। तर्हि तत्र कथयति बहवः पुमांसः यस्याम् इति बहुव्रीहौ, नाम यस्यां सभायां वा यस्यां नगर्यां वा एवं रीत्या अन्यपदार्थः तत्र अध्याहर्तुं शक्यः। बहवः पुमांसः यस्याम् इति बहुव्रीहौ सुब्लुकी, बहुव्रीहिः भवति। अलौकिकविग्रहः कथं? तत्र बहुजस् पुं जस् अनेकमन्यपदार्थ इत्यनेन समासः प्रातिपदिकसंज्ञा सुब्लुक् बहुपुंस् एवं खलु। सुब्लुकी कथयति निमित्तापायात् असो निवृत्तौ, नाम सर्वनामस्थानपरकत्वमेव नास्ति, तर्हि असुङः अपि निवृत्तिः भवति एवं खलु। कथयति बहुपुंसशब्दात् उगित्वात् ङीपि पुंसशब्दः। इतः अग्रे पुनः पठिष्यामः।
वस्तुतः एषा बहवः पुमांसः यस्याम् इति उक्तं खलु, इतः आरभ्य एव वयम् अग्रे द्रक्ष्यामः। अपि च प्रकृते उकारः उच्चारणार्थकः एव वर्तते, उगित् नास्ति इति विषयमपि अग्रिमे पाठे वयं प्रतिपादयिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे अयम् 870तमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।